ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याः द्वितीयभागस्य अष्टमः पाठः। अष्टमः अकारान्तः पुल्लिङ्गः अष्टमशब्दः प्रथमा विभक्तिः एकवचनं पाठः। अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनम्। अष्टमः विशेषणं पाठः विशेष्यः। अष्टानां पूरणः अष्टमः आठवां पाठ। गृध्रमार्जारयोः अकारान्तः पुल्लिङ्गः गृध्रमार्जारशब्दः षष्ठी विभक्तिः द्विवचनं। गृध्रश्च मार्जारश्च गृध्रमार्जारौ तयोः गृध्रमार्जारयोः। गिद्ध और बिल्ले की कथा। आसीत् भागीरथ्यास्तीरे कश्चिन् महान् पर्कटे वृक्षः। आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं भागीरथ्याः ईकारान्तः स्त्रीलिङ्गः भागीरथी शब्दः षष्ठी विभक्तिः एकवचनं। तीरे अकारान्तः नपुंसकलिङ्ग तीरशब्दः सप्तमी विभक्तिः एकवचनं। कश्चित् अव्ययः महान् तकारान्तः पुल्लिङ्गः महत् शब्दः प्रथमा विभक्तिः एकवचनं। पर्कटी वृक्षः अकारान्तः पुल्लिङ्गः पर्कटी वृक्षशब्दः प्रथमा विभक्तिः एकवचनं। कश्चित् महान् विशेषणे पर्कटी वृक्षः विशेष्यः। पर्कटी चासु वृक्षश्च पर्कटी वृक्षः। भागीरथी के तट पर कोई महान बरगद का वृक्ष था। तस्य कोटरे प्रत्यवसत् वृद्धत्वात् गलितनखो विनष्टदृष्टिर्जरद्गवो नाम गृध्रः। तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं। कोटरे अकारान्तः पुल्लिङ्गः कोटरशब्दः सप्तमी विभक्तिः एकवचनं। प्रत्यवसत् प्रतिपूर्वक वसनिवासे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। वृद्धत्वात् अकारान्तः नपुंसकलिङ्ग वृद्धत्वशब्दः पञ्चमी विभक्तिः एकवचनं। गलितनखः अकारान्तः पुल्लिङ्गः गलितनखशब्दः प्रथमा विभक्तिः एकवचनं। विनष्टदृष्टिः इकारान्तः पुल्लिङ्गः विनष्टदृष्टिशब्दः प्रथमा विभक्तिः एकवचनं। जरद्गवः अकारान्तः पुल्लिङ्गः जरद्गवशब्दः प्रथमा विभक्तिः एकवचनं। नाम नकारान्तः नपुंसकलिङ्ग नामन् शब्दः प्रथमा विभक्तिः एकवचनं। गृध्रः अकारान्तः पुल्लिङ्गः गृध्रशब्दः प्रथमा विभक्तिः एकवचनं। गलितनखः विनष्टदृष्टिः जरद्गवः विशेषणानि गृध्रः विशेष्यः। गलिताः नखाः यस्य सः गलितनखः विनष्टादृष्टिर्यस्य सः विनष्टदृष्टिः। उसके कोटर में वृद्धत्व से गले हुए नाखून वाला दृष्टिहीन जरद्गव नाम का गृध्र रहा। अन्ये च बहवः पक्षिणस्तस्मिन् वृक्षे स्वस्वनीडेष्ववसन्। अन्ये सर्वनाम पुल्लिङ्ग अन्यत् शब्दः प्रथमा विभक्तिः बहुवचनं। च अव्ययः बहवः उकारान्तः पुल्लिङ्गः बहुशब्दः प्रथमा विभक्तिः बहुवचनं। पक्षिणः नकारान्तः पुल्लिङ्गः पक्षिन् शब्दः प्रथमा विभक्तिः बहुवचनं। तस्मिन् सर्वनाम पुल्लिङ्ग तत् शब्दः सप्तमी विभक्तिः एकवचनं। वृक्षे अकारान्तः पुल्लिङ्गः वृक्षशब्दः सप्तमी विभक्तिः एकवचनं। स्वस्वनीडेषु अकारान्तः नपुंसकलिङ्ग स्वस्वनीडशब्दः सप्तमी विभक्तिः बहुवचनं। अवसन् वसनिवासे धातुः लङ्लकार प्रथमपुरुषः बहुवचनम्। अन्ये बहवः विशेषणे पक्षिणः विशेष्यः। तस्मिन् विशेषणं वृक्षे विशेष्यः। स्वस्य नीडं स्वनीडं तेषु स्वनीडेषु। और भी बहुत सारे पक्षी उस वृक्ष पर अपने अपने घोंसले में रहे। ते कृपया तस्य जरद्गवस्य जीवनाय स्वाहारात् किंचित् किंचित् उद्धृत्य तस्माय ददुः। ते सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं। कृपया आकारान्तः स्त्रीलिङ्गः कृपाशब्दः तृतीया विभक्तिः एकवचनं। तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं। जरद्गवस्य अकारान्तः पुल्लिङ्गः जरद्गवशब्दः षष्ठी विभक्तिः एकवचनं। जीवनाय अकारान्तः नपुंसकलिङ्ग जीवनशब्दः चतुर्थी विभक्तिः एकवचनं। स्वाहारात् अकारान्तः पुल्लिङ्गः स्वाहारशब्दः
पंचमी विभक्ति एकवचनं किंचित अव्ययः उद्धृत्य अव्ययः तस्मै सर्वनाम पुल्लिंग तत्शब्दः चतुर्थी विभक्ति एकवचनं अददुः डुदाय दाने धातुः लङ् लकार प्रथम पुरुषः बहुवचनं। स्वस्य आहारः स्वाहारः तस्मात् स्वाहारात्। वे कृपा करके उस जरदगव के जीवन के लिए अपने आहार से थोड़ा थोड़ा निकालकर उसको दिए। तेन आसौ निरवर्तयत जीवित यात्रां। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनम् असौ सर्वनाम पुल्लिंग अदस् शब्दः प्रथमा विभक्तिः एकवचनं निरवर्तयत निर्पूर्वक वृत्तुवर्तने धातुः लङ् लकार प्रथम पुरुषः एकवचनं जीवितयात्राम् आकारान्तः स्त्रीलिंगः जीवितयात्रा शब्दः द्वितीया विभक्तिः एकवचनं जीवितस्य यात्रा जीवितयात्रा ताम जीवितयात्राम उससे वह जीवित यात्रा को आगे बढ़ाया। अरक्षत तेषां शावकान् दिवा बहिर्गतेषु पक्षिषु। अरक्षत रक्षपालने धातुः लङ् लकार प्रथम पुरुषः एकवचनं च अव्ययः तेषां सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः बहुवचनं शावकान् अकारान्तः पुल्लिंगः शावक शब्दः द्वितीया विभक्तिः बहुवचनं दिवा अव्ययः बहिर्गतेषु अकारान्तः पुल्लिंगः बहिर्गत शब्दः बहिः अव्ययः गतेषु अकारान्तः पुल्लिंगः अकारान्तः पुल्लिंगः गत शब्दः सप्तमी विभक्तिः बहुवचनं पक्षिषु नकारान्तः पुल्लिंगः पक्षिन् शब्दः सप्तमी विभक्तिः बहुवचनं। गतेषु विशेषणं पक्षिषु विशेष्यः। दिन में पक्षियों के बाहर जाने पर उनके बच्चों की रक्षा की। अतः कदाचित् दीर्घकर्णो नाम मार्जारस् तत्रागतः खगशावकान् भक्षयितुम्। अथ अव्ययः कदाचित् अव्ययः दीर्घकर्णः अकारान्तः पुल्लिंगः दीर्घकर्ण शब्दः प्रथमा विभक्तिः एकवचनं नाम नकारान्तः नपुंसकलिंग नामन् शब्दः प्रथमा विभक्तिः एकवचनं मार्जारः अकारान्तः पुल्लिंगः मार्जार शब्दः प्रथमा विभक्तिः एकवचनं तत्र अव्ययः आगतः अकारान्तः पुल्लिंगः आगत शब्दः प्रथमा विभक्तिः एकवचनं खगशावकान् अकारान्तः पुल्लिंगः खगशावक शब्दः द्वितीया विभक्तिः बहुवचनं भक्षयितुम् अव्ययः। दीर्घकर्णः विशेषणं मार्जारः विशेष्यः। दीर्घौ कर्णौ यस्य सः दीर्घकर्णः। खगस्य शावकः खगशावकः तान् खगशावकान्। किसी समय दीर्घकर्ण नाम का बिल्ला पक्षियों के बच्चों को खाने के लिए वहां आया। तमायांतं बिडालम आलोक्य कोलाहलः कृतस्तैः खगशिशुभिः। तम सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः एकवचनम् आयांतम्। तकारान्तः पुल्लिंगः आयात शब्दः द्वितीया विभक्तिः एकवचनं बिडालम्। अकारान्तः पुल्लिंगः बिडाल शब्दः द्वितीया विभक्तिः एकवचनम् आलोक्य अव्ययः कोलाहलः अकारान्तः पुल्लिंगः कोलाहल शब्दः प्रथमा विभक्तिः एकवचनं कृतः अकारान्तः पुल्लिंगः कृत शब्दः प्रथमा विभक्तिः एकवचनं तैः सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः बहुवचनं खगशिशुभिः उकारान्तः पुल्लिंगः खगशिशु शब्दः तृतीया विभक्तिः बहुवचनं तम आयांतम विशेषणे बिडालं विशेष्यः। तैः विशेषणं खगशिशुभिः विशेष्यः। उस आए हुए बिडाल को देखकर पक्षियों के बच्चों के द्वारा कोलाहल किया गया। स यदा जरद्गवस्य कर्णपथम आगच्छत् तदा तेनोदितं। सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं यदा अव्ययः जरद्गवः अकारान्तः पुल्लिंगः जरद्गव शब्दः षष्ठी विभक्तिः एकवचनं कर्णपथम्। अकारान्तः पुल्लिंगः कर्णपथ शब्दः द्वितीया विभक्तिः एकवचनं आगच्छत्
गमलृ गतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं तदा अव्ययः तेन सर्वनामपुल्लिङ्ग तत्शब्दः तृतीया विभक्तिः एकवचनम् उदितम् अकारान्तः नपुंसकलिङ्ग उदितशब्दः प्रथमा विभक्तिः एकवचनम्। कर्ण एव पंथाः कर्णपथः तं कर्णपथम। वह जब जरदगव के कानों को सुनाई पड़ा तब उसके द्वारा कहा गया। कोयमायाति कह सर्वनाम पुल्लिंग तत् किम शब्दः प्रथमा विभक्तिः एकवचनम् अयं सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनम् आयाति आंग पूर्वक या प्रापणे धातुः लंग लट लकार प्रथम पुरुषः एकवचनम्। यह कौन आ रहा है? दीर्घकर्णो गृध्रमालोक्य सभयम् अचिन्तयत्। दीर्घकर्णः अकारान्तः पुल्लिङ्गः दीर्घकर्ण शब्दः प्रथमा विभक्तिः एकवचनं गृध्रम् अकारान्तः पुल्लिङ्गः गृध्र शब्दः द्वितीया विभक्तिः एकवचनम् आलोक्य अव्ययः सभयम् अव्ययः अचिन्तयत् चिति संज्ञाने धातुः लंग्लकार प्रथम पुरुषः एकवचनम्। दीर्घकर्ण गृध्र को देखकर भय से सोचा। हा हतोस्मि हा अव्ययः हतः अकारान्तः पुल्लिङ्गः हत शब्दः प्रथमा विभक्तिः एकवचनम् अस्मि असभुवि धातुः लट्लकार उत्तम पुरुषः एकवचनम्। हा मर गया। अधुनास्य सकाशात् पलायितुम् अक्षमोऽहम् अधुना अव्ययः अस्य सर्वनाम पुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं सकाशात् अकारान्तः पुल्लिङ्गः सकाश शब्दः पंचमी विभक्तिः एकवचनं पलायितुम् अव्ययः अक्षमः अकारान्तः पुल्लिङ्गः अक्षम शब्दः प्रथमा विभक्तिः एकवचनम् अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम्। मैं अब इसके समीप से भागने में असमर्थ हूँ। भवतु इदानीं तावद् विश्वासमुत्पाद्यास्य समीपं गच्छामीति। इदानीम् अव्ययः तावत् अव्ययः विश्वासम् अकारान्तः पुल्लिङ्गः विश्वास शब्दः द्वितीया विभक्तिः एकवचनम् उत्पाद्य अव्ययः अस्य सर्वनाम पुल्लिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं समीपम् अकारान्तः नपुंसकलिङ्ग समीप शब्दः द्वितीया विभक्तिः एकवचनं गच्छामि गमलृ गतौ धातुः लट्लकार उत्तम पुरुषः एकवचनम् इति अव्ययः। अब पहले विश्वास को उत्पन्न करके इसके समीप जाता हूँ ऐसा। उपसृत्य मार्जारो ब्रवीत उपसृत्य अव्ययः मार्जारः अकारान्तः पुल्लिङ्गः मार्जार शब्दः प्रथमा विभक्तिः एकवचनम् अब्रवीत ब्रूय व्यक्तायां वाचे धातुः लंग्लकार प्रथम पुरुषः एकवचनम्। बिल्ला समीप जाकर बोला आर्य त्वामहं वन्दे आर्य अकारान्तः पुल्लिङ्गः आर्य शब्दः संबोधन प्रथमा विभक्तिः एकवचनं त्वां सर्वनाम युष्मत् शब्दः द्वितीया विभक्तिः एकवचनम् अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं वन्दे वदि अभिवादनस्तुत्योः धातुः लट्लकार उत्तम पुरुषः एकवचनम्। हे आर्य मैं तुम्हें अभिवादन करता हूँ। परश्वस्वरेण गृध्रो पृच्छत् परश्वस्वरेण अकारान्तः पुल्लिङ्गः परश्वस्वर शब्दः तृतीया विभक्तिः एकवचनं गृध्रः अकारान्तः पुल्लिङ्गः गृध्र शब्दः प्रथमा विभक्तिः एकवचनम् अपृच्छत् पृच्छ जीप्सायां धातुः लङ्लकार प्रथम पुरुषः एकवचनम्। परश्वश्चासो स्वरश्च परश्वस्वरः तेन परश्वस्वरेण। गृध्र कठोर स्वर से पूछा कस्त्वं कह सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनं त्वं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः एकवचनं। तुम कौन? सो वदत् सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनम् अवदत् वदव्यक्तायां वाचे धातुः लङ्लकार प्रथम पुरुषः एकवचनं। वह बोला बिडालोऽहं बिडालः अकारान्तः पुल्लिङ्गः बिडाल शब्दः प्रथमा विभक्तिः एकवचनम् अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम्। मैं बिल्ला हूँ। गृध्रो ब्रूते
गृध्रः अकारान्तः पुल्लिङ्गः गृध्रशब्दः प्रथमा विभक्तिः एकवचनं। ब्रूते ब्रूञ् व्यक्तायां वाचि धातुः लट् लकार प्रथमपुरुषः एकवचनं। गृध्र बोलता है। दूरम अपसर दूरम अकारान्तः नपुंसकलिंग दूर शब्दः द्वितीया विभक्तिः एकवचनम्। अपसर अपपूर्वक श्री गतौ धातुः लोट् लकार मध्यमपुरुषः एकवचनं। दूरहट् नो चेत् हन्तव्योऽसि मया नो अव्ययः चेत् अव्ययः हन्तव्यः अकारान्तः पुल्लिङ्गः हन्तव्य शब्दः प्रथमा विभक्तिः एकवचनम्। असि असभुवि धातुः लट् लकार मध्यमपुरुषः एकवचनं। मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं। नहीं तो मेरे द्वारा मारे जाओगे। ततः सः मार्जारः अभाषत। ततः अव्ययः सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं। मार्जारः अकारान्तः पुल्लिंगः मार्जार शब्दः प्रथमा विभक्तिः एकवचनम्। अभाषत भाषव्यक्तायां वाचि धातुः लङ् लकार प्रथमपुरुषः एकवचनं। सः विशेषणं मार्जारः विशेष्यः। उसके बाद वह बिल्ला बोला। श्रूयतां तावन्मे वचनं। श्रूयतां श्रु श्रवणे धातुः लोट् लकार प्रथमपुरुषः एकवचनं। तावत् अव्ययः मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं। वचनम् अकारान्तः नपुंसकलिंग वचन शब्दः प्रथमा विभक्तिः एकवचनं। पहले मेरे वचन को सुनो। ततो यद्यहं वध्यस्तर्हि हन्तव्यः। ततः अव्ययः यदि अव्ययः अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं। वध्यः अकारान्तः पुल्लिङ्गः वध्य शब्दः प्रथमा विभक्तिः एकवचनं। तर्हि अव्ययः हन्तव्यः अकारान्तः पुल्लिङ्गः हन्तव्य शब्दः प्रथमा विभक्तिः एकवचनं। उसके बाद यदि मैं मारे जाने योग्य हूँ तो मारा जाना चाहिए। यतो जातिमात्रेण न कश्चित् क्वचित् धन्यते पूज्यते वा। यतः अव्ययः जातिमात्रेण अकारान्तः पुल्लिङ्गः जातिमात्रशब्दः तृतीया विभक्तिः एकवचनं। न अव्ययः कश्चित् अव्ययः क्वचित् अव्ययः। हन्यते हन हिंसागत्योः धातुः लट् लकार प्रथमपुरुषः एकवचनं। पूज्यते पूजायां धातुः लट् लकार प्रथमपुरुषः एकवचनं। वा अव्ययः। क्योंकि केवल जाति मात्र से न कोई कहीं मारा जाता है न पूजा जाता है। व्यवहारं परिज्ञाय वध्यः पूज्योऽथवा भवेत्। व्यवहारम् अकारान्तः पुल्लिङ्गः व्यवहार शब्दः द्वितीया विभक्तिः एकवचनं। परिज्ञाय अव्ययः वध्यः अकारान्तः पुल्लिङ्गः वध्य शब्दः प्रथमा विभक्तिः एकवचनं। पूज्यः अकारान्तः पुल्लिङ्गः पूज्य शब्दः प्रथमा विभक्तिः एकवचनम्। अथ अव्ययः वा अव्ययः भवेत् भूसत्तायां धातुः विधिलिङ् लकार प्रथमपुरुषः एकवचनं। व्यवहार को जानकर मारा जाना चाहिए अथवा पूजा जाना चाहिए। गृध्रः पृच्छति। ब्रूहि किमर्थमागतोऽसि। गृध्रः अकारान्तः पुल्लिङ्गः गृध्रशब्दः प्रथमा विभक्तिः एकवचनं। पृच्छति प्रछ जीप्सायां धातुः लट् लकार प्रथमपुरुषः एकवचनं। ब्रूहि ब्रूहि व्यक्तायां वाचे धातुः लोट् लकार मध्यमपुरुषः एकवचनं। किमर्थम् अव्ययः आगतोऽसि अकारान्तः पुल्लिङ्गः आगतशब्दः प्रथमा विभक्तिः एकवचनं। असि असभुवि धातुः लट् लकार मध्यमपुरुषः एकवचनं। गृध्र पूछता है। बोलो किस लिए आए हो। बिडालो न्यवेदयत्। बिडालो बिडालः अकारान्तः पुल्लिङ्गः बिडाल शब्दः प्रथमा विभक्तिः एकवचनं। न्यवेदयत् निपूर्वक विधचेतनाख्यान निवासेषु धातुः लङ् लकार प्रथमपुरुषः एकवचनं। बिडाल ने निवेदन किया। अहमत्र गंगातीरे वसामि चान्द्रायण व्रतम् आचरन्। अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम्। अत्र अव्ययः गंगातीरे अकारान्तः नपुंसकलिङ्ग गंगातीर शब्दः सप्तमी विभक्तिः एकवचनं। वसामि वसनिवासे धातुः लट् लकार उत्तमपुरुषः एकवचनं। चान्द्रायण व्रतम् अकारान्तः पुल्लिङ्गः चान्द्रायण व्रत शब्दः
द्वितीया विभक्तिः एकवचनम् आचरन् चरगति भक्षणयोः धातुः लङ्लकार प्रथमपुरुषः बहुवचनम् गङ्गायाः तीरं गङ्गातीरं तस्मिन् गङ्गातीरे चन्द्रस्य अयनमेव अयनमत्र इति चान्द्रायणं चान्द्रायणस्य व्रतः चान्द्रायणव्रतः तं चान्द्रायणव्रतम्। मैं यहाँ गंगा के तट पर चांद्रायण व्रत को आचरण करता हुआ रहता हूँ। यूयं धर्मज्ञानरताः विश्वासभूमयः गुरवः इति प्रस्तुवन्ति पक्षिणः सर्वे ममाग्रे। यूयं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः बहुवचनं धर्मज्ञानरताः अकारान्तः पुल्लिङ्गः धर्मज्ञानरतशब्दः प्रथमा विभक्तिः बहुवचनं विश्वासभूमयः इकारान्तः पुल्लिङ्गः विश्वासभूमिशब्दः प्रथमा विभक्तिः बहुवचनं गुरवः उकारान्तः पुल्लिङ्गः गुरुशब्दः प्रथमा विभक्तिः बहुवचनम् इति अव्ययः प्रस्तुवन्ति प्रपूर्वक ष्टुयि स्तुतौ धातुः लट्लकार प्रथमपुरुषः बहुवचनं पक्षिणः अकार नकारान्तः पुल्लिङ्गः पक्षिण शब्दः प्रथमा विभक्तिः बहुवचनं सर्वे सर्वनाम पुल्लिङ्ग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनम् अग्रे अव्ययः। धर्मज्ञानरताः विश्वासभूमयः विशेषणे गुरवः विशेष्यः सर्वे विशेषणं पक्षिणः विशेष्यः धर्मस्य ज्ञानं धर्मज्ञानं तस्मिन् रतः धर्मज्ञानरतः ते धर्मज्ञानरताः विश्वासस्य भूमिः विश्वासभूमिः ते विश्वासभूमयः। आप धर्मज्ञान में लगे हुए विश्वास के योग्य गुरु हैं ऐसा सारे पक्षी मेरे आगे स्तुति करते हैं। अतः अहम इह आगतः भवद्भ्यो धर्मं श्रोतुम् इति। अतः अव्ययः इह अहम सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम् इह अव्ययः आगतः अकारान्तः पुल्लिङ्गः आगत शब्दः प्रथमा विभक्तिः एकवचनं भवद्भ्यः सर्वनाम पुल्लिङ्ग भवतु शब्दः पंचमी विभक्तिः बहुवचनं धर्मम् अकारान्तः पुल्लिङ्गः धर्मशब्दः द्वितीया विभक्तिः एकवचनं श्रोतुम् अव्ययः इति अव्ययः। इसलिए मैं आपसे धर्म सुनने के लिए यहाँ आया हूँ। ततः सौम्यस्वरेण गृध्रो वदत्। ततः अव्ययः सौम्यस्वरेण अकारान्तः पुल्लिङ्गः सौम्यस्वर शब्दः तृतीया विभक्तिः एकवचनं गृध्रः अकारान्तः पुल्लिङ्गः गृध्रशब्दः प्रथमा विभक्तिः एकवचनम् अवदत्। वदव्यक्तायां वाचि धातुः लट्लकार लङ्लकार प्रथमपुरुषः एकवचनं सौम्यश्चासो स्वरश्च सौम्यस्वरः तेन सौम्यस्वरेण। उसके बाद सौम्यस्वर से गृध्र बोला। मार्जारो भवति मांसरुचिः। मार्जारः अकारान्तः पुल्लिङ्गः मार्जार शब्दः प्रथमा विभक्तिः एकवचनं भवति भूसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनं मांसरुचिः इकारान्तः पुल्लिङ्गः मांसरुचि शब्दः प्रथमा विभक्तिः एकवचनं मांसरुचिः विशेषणं मार्जारः विशेष्यः। मांसे रुचिः यस्य सह मांसरुचिः। बिल्ला मांस में रुचि रखने वाला होता है। अत्र वसन्ति च विहगडिम्बाः। अत्र अव्ययः वसन्ति वसनिवासे धातुः लट्लकार प्रथमपुरुषः बहुवचनं च अव्ययः विहगडिम्बाः अकारान्तः पुल्लिङ्गः विहगडिम्बशब्दः प्रथमा विभक्तिः बहुवचनं विहगानां डिम्बाः विहगडिम्बाः। और यहाँ पक्षियों के बच्चे रहते हैं। तेनाहम एवं ब्रवीमि। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनम् अहम सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम् एवं अव्ययः ब्रवीमि। ब्रूयि व्यक्तायां वाचि धातुः लट्लकार उत्तमपुरुषः एकवचनम्। उससे मैं ऐसा बोलता हूँ। तदाकर्ण्य बिडालो भूमिं स्पृष्ट्वा कर्णौ स्पृशति ब्रूते च। तत् सर्वनाम नपुंसकलिंग तत्शब्दः द्वितीया विभक्तिः एकवचनम् आकर्ण्य
अव्ययः बिडालः अकारान्तः पुल्लिङ्गः बिडालशब्दः प्रथमा विभक्तिः एकवचनं भूमिम् इकारान्तः स्त्रीलिङ्गः भूमिशब्दः द्वितीया विभक्तिः एकवचनं स्पृष्ट्वा अव्ययः कर्णौ अकारान्तः पुल्लिङ्गः कर्णशब्दः द्वितीया विभक्तिः द्विवचनं स्पृशति स्पृश संस्पर्शने धातुः लट्लकार प्रथमपुरुषः एकवचनं ब्रूते ब्रूयं व्यक्तायां वाचे धातुः लट्लकार प्रथमपुरुषः एकवचनं च अव्ययः। बिल्ला उसको सुनकर भूमि को स्पर्श करके और कानों को छूकर बोलता है, मया धर्मशास्त्रं श्रुत्वा दुष्करमिदं व्रतम् अंगीकृतं। मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं धर्मशास्त्रम् अकारान्तः नपुंसकलिङ्ग धर्मशास्त्र शब्दः द्वितीया विभक्तिः एकवचनं श्रुत्वा अव्ययः दुष्करम् अकारान्तः पुल्लिङ्गः दुष्कर शब्दः अकारान्तः नपुंसकलिङ्ग दुष्कर शब्दः द्वितीया विभक्तिः एकवचनम् इदं सर्वनाम नपुंसकलिङ्ग इदं शब्दः द्वितीया विभक्तिः एकवचनं व्रतम् अकारान्तः नपुंसकलिङ्ग व्रत शब्दः द्वितीया विभक्तिः एकवचनम् अंगीकृतम् अकारान्तः नपुंसकलिङ्ग अंगीकृत शब्दः प्रथमा विभक्तिः एकवचनम्। धर्मस्य शास्त्रं धर्मशास्त्रं तत् धर्मशास्त्रं दुःखेन क्रियते इति दुष्करः तम दुष्करम। मेरे द्वारा धर्मशास्त्र सुना गया, मेरे द्वारा धर्मशास्त्र सुनकर यह दुष्कर व्रत स्वीकार किया गया। अहिंसा परमो धर्मः इति न केवलं मया ज्ञातं किन्तुआचरितम् इति। अहिंसा आकारान्तः स्त्रीलिङ्गः अहिंसा शब्दः प्रथमा विभक्तिः एकवचनं परमः अकारान्तः पुल्लिङ्गः परमशब्दः प्रथमा विभक्तिः एकवचनं धर्मः अकारान्तः पुल्लिङ्गः धर्मशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः न अव्ययः केवलम् अकारान्तः नपुंसकलिङ्ग केवलशब्दः प्रथमा विभक्तिः एकवचनं मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं ज्ञातम् अकारान्तः नपुंसकलिङ्ग ज्ञातशब्दः प्रथमा विभक्तिः एकवचनं किन्तु अव्ययः आचरितम् अकारान्तः नपुंसकलिङ्ग आचरित शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। परमः विशेषणं धर्मः विशेष्यः। अहिंसा परम धर्म होता है ऐसा न केवल मेरे द्वारा जाना गया किंतु आचरण में लाया गया। एवं विश्वास्य स्थितः सः आखभुक् तरुकोटरे जरद्गवस्य सन्निधौ। एवं अव्ययः विश्वास्य अव्ययः स्थितः अकारान्तः पुल्लिङ्गः स्थित शब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं आखुभुक्। जकारान्तः पुल्लिङ्गः आखभुज् शब्दः प्रथमा विभक्तिः एकवचनं तरुकोटरे अकारान्तः पुल्लिङ्गः तरुकोटर शब्दः सप्तमी विभक्तिः एकवचनं जरद्गवस्य अकारान्तः पुल्लिङ्गः जरद्गव शब्दः षष्ठी विभक्तिः एकवचनं सन्निधौ इकारान्तः पुल्लिङ्गः सन्निधि शब्दः सप्तमी विभक्तिः एकवचनम्। आखून् भुङ्क्ते इति आखभुक्। तरोः कोटरः तरुकोटरः तस्मिन् तरुकोटरे ऐसा विश्वास दिलाकर वह बिल्ला पेड़ के कोटर में जरद्गव के समीप ठहरा। प्रतिदिनं च विहंगम पोतान् आक्रम्य कोटरमानीय खादति स्म विश्रब्धम्। प्रतिदिनम् अव्ययः च अव्ययः विहंगम पोतान् अकारान्तः पुल्लिङ्गः विहंगम पोत शब्दः द्वितीया विभक्तिः बहुवचनम् आक्रम्य अव्ययः कोटरम् अकारान्तः पुल्लिङ्गः कोटर शब्दः द्वितीया विभक्तिः एकवचनम् आनीय अव्ययः खादति खाद्रिभक्षणे धातुः लट्लकार प्रथमपुरुषः एकवचनं स्म अव्ययः विश्रब्धम् अव्ययः। और प्रतिदिन पक्षियों के बच्चों को मारकर कोटर में लाकर चुपचाप खाता था। दिनेषु गच्छत्सु येषामुपत्यानि खादितानि तैः शोकार्तैः पक्षिभिः इतस्ततो जिज्ञासा समारब्धा। दिनेषु
अकारान्तः नपुंसकलिंग दिन शब्दः सप्तमी विभक्तिः बहुवचनं गच्छत्सु। तकारान्तः नपुंसकलिंग गच्छत् शब्दः सप्तमी विभक्तिः बहुवचनं येषां। सर्वनाम पुल्लिंग यत् शब्दः षष्ठी विभक्तिः बहुवचनं अपत्यानि। अकारान्तः नपुंसकलिंग अपत्य शब्दः प्रथमा विभक्तिः बहुवचनं खादितानि। अकारान्तः नपुंसकलिंग खादित शब्दः प्रथमा विभक्तिः बहुवचनं तैः। सर्वनाम पुल्लिंग तत् शब्दः तृतीया विभक्तिः बहुवचनं शोकार्तैः। अकारान्तः पुल्लिंगः शोकार्थ शब्दः तृतीया विभक्तिः बहुवचनं पक्षिभिः। नकारान्तः पुल्लिंगः पक्षि शब्दः पक्षिन् शब्दः तृतीया विभक्तिः बहुवचनं इतस्ततः अव्ययः जिज्ञासा। आकारान्तः स्त्रीलिंगः जिज्ञासा शब्दः प्रथमा विभक्तिः एकवचनं समारब्धा। आकारान्तः स्त्रीलिंगः समारब्धा शब्दः प्रथमा विभक्तिः एकवचनं। दिनेषु विशेषणं गच्छत्सु विशेष्यः। खादितानि विशेषणम् अपत्यानि विशेष्यः। तैः शोकार्तैः विशेषणे पक्षिभिः विशेष्यः। समारब्धा विशेषणं जिज्ञासा विशेष्यः। कुछ दिनों के बीतने पर जिनके बच्चे खा लिए गए उनके द्वारा उन शोक से पीड़ितों के द्वारा शोक से पीड़ित पक्षियों के द्वारा इधर उधर जिज्ञासा प्रारंभ की गई। तत्परिज्ञाय मार्जारः कोटरान् निभृतं निसृत्य बहिः पलायितः। तत् सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं परिज्ञाय अव्ययः मार्जारः। अकारान्तः पुल्लिंगः मार्जार शब्दः प्रथमा विभक्तिः एकवचनं कोटरात्। अकारान्तः पुल्लिंगः कोटर शब्दः पंचमी विभक्तिः एकवचनं निभृतम् अव्ययः निसृत्य अव्ययः बहिः अव्ययः पलायितः। अकारान्तः पुल्लिंगः पलायित शब्दः प्रथमा विभक्तिः एकवचनं। बिल्ला उसको जानकर चुपचाप कोटर से निकलकर बाहर भाग गया। पक्षिभिरितस्ततो निरूपयद्भिः प्राप्तानि कोटरे शावकास्थीनि। पक्षिभिः नकारान्तः पुल्लिंगः पक्षिन् शब्दः तृतीया विभक्तिः बहुवचनं इतस्ततः अव्ययः निरूपयद्भिः। तकारान्तः पुल्लिंगः निरूपयत् शब्दः तृतीया विभक्तिः बहुवचनं प्राप्तानि। अकारान्तः नपुंसकलिंग प्राप्त शब्दः प्रथमा विभक्तिः बहुवचनं कोटरे। अकारान्तः पुल्लिंगः कोटर शब्दः सप्तमी विभक्तिः एकवचनं शावकास्थीनि। नकारान्तः पुल्लिंगः शावकास्थिन् शब्दः प्रथमा विभक्तिः बहुवचनं। इधर उधर ढूंढते हुए पक्षियों के द्वारा कोटर में पक्षियों के हड्डियां प्राप्त किए गए। ततः अमुनैव जरद्गवेन अस्माकं शावकाः खादिताः इति सर्वैः पतत्रिभिः निश्चित्य व्यापादितः स गृध्रः। ततः अव्ययः अमुना। सर्वनाम पुल्लिंग अदस् शब्दः तृतीया विभक्तिः एकवचनं एव अव्ययः जरद्गवेन। अकारान्तः पुल्लिंगः जरद्गव शब्दः तृतीया विभक्तिः एकवचनं अस्माकं। सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः बहुवचनं शावकाः। अकारान्तः पुल्लिंगः शावक शब्दः प्रथमा विभक्तिः बहुवचनं खादिताः। अकारान्तः पुल्लिंगः खादित शब्दः प्रथमा विभक्तिः बहुवचनम् इति अव्ययः सर्वैः। सर्वनाम पुल्लिंग सर्वशब्दः तृतीया विभक्तिः बहुवचनं पतत्रिभिः। नकारान्तः पुल्लिंगः पतत्रिन् शब्दः तृतीया विभक्तिः बहुवचनं निश्चित्य अव्ययः व्यापादितः। अकारान्तः पुल्लिंगः व्यापादित शब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं गृध्रः। अकारान्तः पुल्लिंगः गृध्र शब्दः प्रथमा विभक्तिः एकवचनं। अमुना विशेषणं जरद्गवेन विशेष्यः। खादिताः विशेषणं शावकाः विशेष्यः। सर्वैः विशेषणं पतत्रिभिः विशेष्यः। व्यापादितः सः विशेषणे गृध्रः विशेष्यः। उसके बाद इसी जरद्गव के द्वारा हमारे बच्चे खा लिए गए ऐसा सभी पक्षियों के द्वारा निश्चित करके वह गृध्र मारा गया। अज्ञातकुलशीलस्य वासो देयो न कस्यचित्
हतो मार्जारदोषेण निरागस्को जरद्गवः। अज्ञातकुलशीलस्य अकारान्तः पुल्लिङ्गः अज्ञातकुलशीलशब्दः षष्ठी विभक्तिः एकवचनं वासः अकारान्तः पुल्लिङ्गः वासशब्दः प्रथमा विभक्तिः एकवचनं देयः अकारान्तः पुल्लिङ्गः देयशब्दः प्रथमा विभक्तिः एकवचनं न अव्ययः कस्यचित् अव्ययः। हतः अकारान्तः पुल्लिङ्गः हतशब्दः प्रथमा विभक्तिः एकवचनं मार्जारदोषेण अकारान्तः पुल्लिङ्गः मार्जारदोषशब्दः तृतीया विभक्तिः एकवचनं। निरागस्कः अकारान्तः पुल्लिङ्गः निरागस्कशब्दः प्रथमा विभक्तिः एकवचनं जरद्गवः अकारान्तः पुल्लिङ्गः जरद्गवशब्दः प्रथमा विभक्तिः एकवचनं। कस्यचित् विशेषणम् अज्ञातकुलशीलस्य विशेष्यः देयः विशेषणं वासः विशेष्यः। हतः निरागस्कः विशेषणे जरद्गवः विशेष्यः। अज्ञाते कुलशीले यस्य सः अज्ञातकुलशीलः तस्य अज्ञातकुलशीलस्य। निर्गतः रागः यस्मात् सः निरागस्कः। मार्जारस्य दोषः मार्जारदोषः तेन मार्जारदोषेण। जिसका कुलशील अज्ञात है ऐसे किसी को भी निवास नहीं देना चाहिए, क्योंकि मार्जार के दोष के द्वारा राग रहित जरद्गौ मारा गया। इति अष्टमः पाठः।